ओम भद्रंगरणे विष्णुयाम देवा भद्रम श्री महाक्षेत्राः श्रीरंगे श्रीमदे वैरेन्द्रगोः ओं स्वस्थ्रेन्द्रो वृद्धश्रवा स्वस्थ न पूषा विश्वेदाः स्वस्थ न चारको अरिष्ठने स्वस्थ नो बृहद्वजो तन्मामोदु तदवकारमोदोवतु मामोवतोच्चारम् ओं शान्ति शान्ति शान्तिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं दर्पमसि त्वमेव हर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं सविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्व माम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानुमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवानरात्तात् सर्वतो मां पाहि पाहि सन्नात् त्वं मां मयस्वञ्जन्मयः त्वमासन्नमयस्त्वं ब्रह्ममयः त्वं जगदानन्दात्रिलोचि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगति तद्वत्त्वो जायते सर्वं जगति तद्वत्त्व तिष्ठति सर्वं जगति तद्वै लयमेष्यति सर्वं जगति तद्वै प्रत्येति त्वं भूमिरा भूमिरोचितः पञ्चत्वारि वा पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः मूलाधारस्तोषनित्यं त्वं शक्तित्रयातीतः त्वां योगिनोऽध्यायन्त्रिविकम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वो गणानिपूर्वमन्त्यागवर्णानिन्द्रनन्दनम् अनुसारपरतरः रवेन्द्रसितम् कारेण रथम् एतत्त्वमनुस्वरूपं प्रकारपूर्वरूपम् ॐ नन्दनमये नमः एकदन्तं जलभस्तं पाषणं कृतकारणं तदं जलं हस्तं विभ्राणं मूषकं